ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇಂದು ನಾಗರ ಪಂಚಮಿ ಈ ನಾಗರ ಪಂಚಮಿಯ ವಿಶೇಷತೆಯೆಂದರೆ ಇವತ್ತು ಇಡೀ ದಿನ ಪಂಚಮಿ ತಿಥಿ ಇದೆ ನಾಗದೇವರ ವಿಶೇಷ ದಿನವಾದ ಎಂದು ನಾವು ಸರ್ವಬಾಧಾನಾಶಕ ನಾಗಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ಸರ್ವವಾದಿ ನಾಶವಾಗುತ್ತದೆ ಎಲ್ಲಾ ಕೆಲಸದಲ್ಲೂ ವಿಜಯ ದೊರೆಯುತ್ತದೆ ಇಲ್ಲದವರಿಗೆ ಸಂತಾನ ಭಾಗ್ಯ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಂತಾನದ ರಕ್ಷಣೆಯೂ ಆಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ತಪ್ಪದೆ ಕೇಳಿ ಮತ್ತು ತ್ವರಿತವಾಗಿ ಫಲವನ್ನು ಪಡೆದುಕೊಳ್ಳಿ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಸರ್ವಭೂತಗಳ ಉತ್ಪತ್ತಿ ಹೇಗೆ ಆಗುತ್ತದೆ ಎಂದು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಮಮ ಯೋ ತಸ್ಮಿನ್ ಗರ್ಭಂ ದಧಾಮ್ಯಹಂ ದಹಂ ಸರ್ವಭೂತಾನಾಂ ತತೋ ಭವತಿ ಭಾರತ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಭಾರತನೇ ಮಹದ್ರಹ್ಮ ಅಂದರೆ ಪ್ರಕೃತಿ ನನ್ನಯೋನಿಯು ಯೋನಿಯು ಅಂದರೆ ಗರ್ಭಧಾನ ಸ್ಥಾನವು ನಾನು ಅದರಲ್ಲಿ ಗರ್ಭವನ್ನು ಇಡುವೆನು ಬಳಿಕ ಸರ್ವಭೂತಗಳ ಉತ್ಪತ್ತಿಯು ಆಗುವುದು ಎಂದು ಭಕ್ತರೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ನಾಗದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ तो वीडियो गे लाइक माडी भक्तरे कन्नु मुच्छी मंत्रवन्नु ಪೂರ್ತಿ 108 ಸರ್ತಿ ಕೆ ಏಳಿ ಸರ್ವ ಬಾಧಾ ವಿನಿರ್ಮुक्तಃ ಸರ್ವತ್ರಾ ವಿಜಯೀ ಭವೇತ್ ಸಂತಾನಂ ಪ್ರಾಪ್್ಯತೇನೂನಂ ಸಂತಾನಸ್ಯ ಚ ರಕ್ಷಕಾಃ ಸರ್ವ ಬಾಧಾ ವಿನಿರ್ಮुक्तಃ ಸರ್ವತ್ರಾ ವಿಜಯೀ ಭವೇತ್ सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः बाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयीभवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयीभवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र भवेत् सन्तानम् प्राप्यते नूनम् सन्तानस्य च रक्षकाः